हरि ओम सुप्रभातम अथ सुभाषितम दातृत्वं प्रियवक्तृत्वं धीरत्वं उचितज्ञता दातृत्वं प्रियवक्तृत्वं धीरत्वं उचितज्ञता अभ्यासेन न लभ्यन्ते चत्वारः सहजा गुणः अभ्यासेन न लभ्यन्ते चत्वारः सहजा गुणः दातृत्वं प्रियवक्तृत्वं धीरत्वम् उचितज्ञता इति एते चत्वारः सहजः गुणः अभ्यासेन न लभ्यन्ते मनुष्याणां दयादाक्षिण्यादयः बहवः गुणाः अस्मिन् संसारे परिदृश्यन्ते एते तु सहजाताः गुणाः एव परन्तु शास्त्ररचना गानादयः केचन इतरे गुणाः सन्ति ये अभ्यासेन एव प्राप्यन्ते परन्तु दानशीलता प्रियवचनं कार्यसम्पादने प्रतिबद्धता कर्तव्याकर्तव्यज्ञाने निष्ठा इति चत्वारः गुणाः सहजः कदापि अभ्यासेन न लभ्यन्ते दानेन प्रियवाक्यप्रदानेन यथा कालं कार्यसम्पादनेन तथा कर्तव्याकर्तव्यज्ञानेन च सर्वे तुष्यन्ति यः जनः एतेषां चतुर्णां स्वाभाविकगुणानाम् अधिकारी सः कृतार्थः धन्यः च अस्मिन् जीवने भवति इति अत्र नास्ति कश्चित् संशयलेशः अतः अस्माभिः एते चत्वारगुणाः सदा सर्वदा आहरणीयः धन्यवादः हरि ओम्।